जय श्री कुल देवता। परिवार पर आने वाले संकट, व्यापार में रुकावटें, रोग शोक और वंश पर पड़ने वाले अदृश्य दोष, सबका नाश विष्णु वंश रक्षा स्तोत्र के नित्य 11 पाठ श्रवण मात्र से होता है। आइए हम सब मिलकर भगवान विष्णु का यह दिव्य स्तोत्र सुने और अपने पूरे वंश की रक्षा, समृद्धि और कल्याण की प्रार्थना करें। श्री विष्णुवंश रक्षा स्तोत्रम्। ॐ नमो विष्णवे देवाय वंशनाथाय शाश्वते रक्ष त्वं मम वंशं च दीनबन्धो जनार्दन। सम्पत्तिसिद्धिदं नित्यं सर्वकार्यप्रदायकं वंशरक्षा करो देव गोविन्दं करुणानिधे। दुःखदारिद्र्यनाशाय विष्णो त्वं शरणं गता परिवारं च मे पालय भक्तवत्सल माधव। व्यापारे वा गृहे वा च रोगशोकभयेषु च रक्षणं कुरु मे नित्यं लक्ष्मीनाथ नमोऽस्तु ते। यत्र यत्र कुटुम्बं मे तत्र तत्र जनार्दन सुरक्षा त्वं प्रयच्छाशो सौख्यसम्पत्तिवर्धना। कुलदोषसमुद्भूता विघ्नसन्ततिराशु मे हरस त्वं मधुसूदन वंशपाला नमोऽस्तु ते। सुपुत्रपौत्रसम्पत्तिं सौख्यमायुः सुखं धनं ददातु मे हरिः शाश्वं वंशनाथो दयानिधि। धर्मार्थकाममोक्षाश्च चतुर्वर्गफलप्रदा वंशाय मे श्रीविष्णो भव सर्वफलप्रदः। यः पठेत् प्रातरुत्थाय विष्णोर्वंशरक्षकं तस्य कुलं चिरं तिष्ठेत् सर्वसौख्यसमन्वितम्। ॐ नमो विष्णवे देवाय वंशनाथाय शाश्वते रक्ष त्वं मम वंशं च दीनबन्धो जनार्दन। सम्पत्तिसिद्धिदं नित्यं सर्वकार्यप्रदायकं वंशरक्षा करो देव गोविन्दं करुणानिधे। दुःखदारिद्र्यनाशाय विष्णो त्वं शरणं गता परिवारं च मे पालय भक्तवत्सल माधव। व्यापारे वा गृहे वा च रोगशोकभयेषु च रक्षणं कुरु मे नित्यं लक्ष्मीनाथ नमोऽस्तु ते। यत्र यत्र कुटुम्बं मे तत्र तत्र जनार्दन सुरक्षा त्वं प्रयच्छाशो सौख्यसम्पत्तिवर्धना। कुलदोषसमुद्भूता विघ्नसन्ततिराशु मे हरस त्वं मधुसूदन वंशपाला नमोऽस्तु ते। सुपुत्रपौत्रसम्पत्तिं सौख्यमायुः सुखं धनं ददातु मे हरिः शाश्वं वंशनाथो दयानिधि। धर्मार्थकाममोक्षाश्च चतुर्वर्गफलप्रदा वंशाय मे श्रीविष्णो भव सर्वफलप्रदः। यः पठेत् प्रातरुत्थाय विष्णोर्वंशरक्षकं तस्य कुलं चिरं तिष्ठेत् सर्वसौख्यसमन्वितम्। ॐ नमो विष्णवे देवाय वंशनाथाय शाश्वते रक्ष त्वं मम वंशं च दीनबन्धो जनार्दन। सम्पत्तिसिद्धिदं नित्यं सर्वकार्यप्रदायकं वंशरक्षा करो देव गोविन्दं करुणानिधे। दुःखदारिद्र्यनाशाय विष्णो त्वं शरणं गता परिवारं च मे पालय। भक्तवत्सल माधव। व्यापारे वा गृहे वा च रोगशोकभयेषु च रक्षणं कुरु मे नित्यं लक्ष्मीनाथ नमोऽस्तु ते। यत्र यत्र कुटुम्बं मे तत्र तत्र जनार्दन सुरक्षा त्वं प्रयच्छाशो सौख्यसम्पत्तिवर्धना। कुलदोषसमुद्भूता विघ्नसन्ततिराशु मे हरस त्वं मधुसूदन वंशपाला नमोऽस्तु ते। सुपुत्रपौत्रसम्पत्तिं सौख्यमायुः सुखं धनं ददातु मे हरिः शाश्वं वंशनाथो दयानिधि। धर्मार्थकाममोक्षाश्च चतुर्वर्गफलप्रदा वंशाय मे श्रीविष्णो भव सर्वफलप्रदः। यः पठेत् प्रातरुत्थाय विष्णोर्वंशरक्षकं तस्य कुलं चिरं तिष्ठेत् सर्वसौख्यसमन्वितम्। ॐ नमो विष्णवे देवाय वंशनाथाय शाश्वते रक्ष त्वं मम वंशं च दीनबन्धो जनार्दन। सम्पत्तिसिद्धिदं नित्यं सर्वकार्यप्रदायकं वंशरक्षा करो देव गोविन्दं करुणानिधे। दुःखदारिद्र्यनाशाय विष्णो त्वं शरणं गता परिवारं च मे पालय भक्तवत्सल माधव। व्यापारे वा गृहे वा च रोगशोकभयेषु च रक्षणं कुरु मे नित्यं लक्ष्मीनाथ नमोऽस्तु ते। यत्र यत्र कुटुम्बं मे तत्र तत्र जनार्दन सुरक्षा त्वं प्रयच्छाशो सौख्यसम्पत्तिवर्धना। कुलदोषसमुद्भूता विघ्नसन्ततिराशु मे हरस त्वं मधुसूदन वंशपाला नमोऽस्तु ते। सुपुत्रपौत्रसम्पत्तिं सौख्यमायुः सुखं धनं ददातु मे हरिः शाश्वं वंशनाथो दयानिधि। धर्मार्थकाममोक्षाश्च चतुर्वर्गफलप्रदा वंशाय मे श्रीविष्णो भव सर्वफलप्रदः। यः पठेत् प्रातरुत्थाय विष्णोर्वंशरक्षकं तस्य कुलं चिरं तिष्ठेत् सर्वसौख्यसमन्वितम्। ॐ नमो विष्णवे देवाय वंशनाथाय शाश्वते रक्ष त्वं मम वंशं च दीनबन्धो जनार्दन। सम्पत्तिसिद्धिदं नित्यं सर्वकार्यप्रदायकं वंशरक्षा करो देव गोविन्दं करुणानिधे। दुःखदारिद्र्यनाशाय विष्णो त्वं शरणं गता परिवारं च मे पालय भक्तवत्सल माधव। व्यापारे वा गृहे वा च रोगशोकभयेषु च रक्षणं कुरु मे नित्यं लक्ष्मीनाथ नमोऽस्तु ते। यत्र यत्र कुटुम्बं मे तत्र तत्र जनार्दन सुरक्षा त्वं प्रयच्छाशो सौख्यसम्पत्तिवर्धना। कुलदोषसमुद्भूता विघ्नसन्ततिराशु मे हरस त्वं मधुसूदन वंशपाला नमोऽस्तु ते। सुपुत्रपौत्रसम्पत्तिं सौख्यमायुः सुखं धनं ददातु मे हरिः शाश्वं वंशनाथो दयानिधि। धर्मार्थकाममोक्षाश्च चतुर्वर्गफलप्रदा वंशाय मे श्रीविष्णो भव सर्वफलप्रदः। यः पठेत् प्रातरुत्थाय विष्णोर्वंशरक्षकं तस्य कुलं चिरं तिष्ठेत् सर्वसौख्यसमन्वितम्। ॐ नमो विष्णवे देवाय वंशनाथाय शाश्वते रक्ष त्वं मम वंशं च दीनबन्धो जनार्दन। सम्पत्तिसिद्धिदं नित्यं सर्वकार्यप्रदायकं वंशरक्षा करो देव गोविन्दं करुणानिधे। दुःखदारिद्र्यनाशाय विष्णो त्वं शरणं गता परिवारं च मे पालय भक्तवत्सल माधव। व्यापारे वा गृहे वा च रोगशोकभयेषु च रक्षणं कुरु मे नित्यं लक्ष्मीनाथ नमोऽस्तु ते। यत्र यत्र कुटुम्बं मे तत्र तत्र जनार्दन सुरक्षा त्वं प्रयच्छाशो सौख्यसम्पत्तिवर्धना। कुलदोषसमुद्भूता विघ्नसन्ततिराशु मे हरस त्वं मधुसूदन वंशपाला नमोऽस्तु ते। सुपुत्रपौत्रसम्पत्तिं सौख्यमायुः सुखं धनं ददातु मे हरिः शाश्वं वंशनाथो दयानिधि। धर्मार्थकाममोक्षाश्च चतुर्वर्गफलप्रदा वंशाय मे श्रीविष्णो भव सर्वफलप्रदः। यः पठेत् प्रातरुत्थाय विष्णोर्वंशरक्षकं तस्य कुलं चिरं तिष्ठेत् सर्वसौख्यसमन्वितम्। ॐ नमो विष्णवे देवाय वंशनाथाय शाश्वते रक्ष त्वं मम वंशं च दीनबन्धो जनार्दन। सम्पत्तिसिद्धिदं नित्यं सर्वकार्यप्रदायकं वंशरक्षा करो देव गोविन्दं करुणानिधे। दुःखदारिद्र्यनाशाय विष्णो त्वं शरणं गता परिवारं च मे पालय भक्तवत्सल माधव। व्यापारे वा गृहे वा च रोगशोकभयेषु च रक्षणं कुरु मे नित्यं लक्ष्मीनाथ नमोऽस्तु ते। यत्र यत्र कुटुम्बं मे तत्र तत्र जनार्दन सुरक्षा त्वं प्रयच्छाशो सौख्यसम्पत्तिवर्धना। कुलदोषसमुद्भूता विघ्नसन्ततिराशु मे हरस त्वं मधुसूदन वंशपाला नमोऽस्तु ते। सुपुत्रपौत्रसम्पत्तिं सौख्यमायुः सुखं धनं ददातु मे हरिः शाश्वं वंशनाथो दयानिधि। धर्मार्थकाममोक्षाश्च चतुर्वर्गफलप्रदा वंशाय मे श्रीविष्णो भव सर्वफलप्रदः। यः पठेत् प्रातरुत्थाय विष्णोर्वंशरक्षकं तस्य कुलं चिरं तिष्ठेत् सर्वसौख्यसमन्वितम्। ॐ नमो विष्णवे देवाय वंशनाथाय शाश्वते रक्ष त्वं मम वंशं च दीनबन्धो जनार्दन। सम्पत्तिसिद्धिदं नित्यं सर्वकार्यप्रदायकं वंशरक्षा करो देव गोविन्दं करुणानिधे। दुःखदारिद्र्यनाशाय विष्णो त्वं शरणं गता परिवारं च मे पालय भक्तवत्सल माधव। व्यापारे वा गृहे वा च रोगशोकभयेषु च रक्षणं कुरु मे नित्यं लक्ष्मीनाथ नमोऽस्तु ते। यत्र यत्र कुटुम्बं मे तत्र तत्र जनार्दन सुरक्षा त्वं प्रयच्छाशो सौख्यसम्पत्तिवर्धना। कुलदोषसमुद्भूता विघ्नसन्ततिराशो मे हरस त्वं मधुसूदना वंशपाला नमोऽस्तु ते। सुपुत्रपौत्रसम्पत्तिं सौख्यमायुः सुखं धनं ददातु मे हरिः शाश्वं वंशनाथो दयानिधि। धर्मार्थकाममोक्षाश्च चतुर्वर्गफलप्रदा वंशाय मे श्रीविष्णो भव सर्वफलप्रदः। यः पठेत् प्रातरुत्थाय विष्णोर्वंशरक्षकं तस्य कुलं चिरं तिष्ठेत् सर्वसौख्यसमन्वितम्। ॐ नमो विष्णवे देवाय वंशनाथाय शाश्वते रक्ष त्वं मम वंशं च दीनबन्धो जनार्दन। सम्पत्तिसिद्धिदं नित्यं सर्वकार्यप्रदायकं वंशरक्षा करो देव गोविन्दं करुणानिधे। दुःखदारिद्र्यनाशाय विष्णो त्वं शरणं गता परिवारं च मे पालय भक्तवत्सल माधव। व्यापारे वा गृहे वा च रोगशोकभयेषु च रक्षणं कुरु मे नित्यं लक्ष्मीनाथ नमोऽस्तु ते। यत्र यत्र कुटुम्बं मे तत्र तत्र जनार्दन सुरक्षा त्वं प्रयच्छाशो सौख्यसम्पत्तिवर्धना। कुलदोषसमुद्भूता विघ्नसन्ततिराशु मे हरस त्वं मधुसूदना वंशपाला नमोऽस्तु ते। सुपुत्रपौत्रसम्पत्तिं सौख्यमायुः सुखं धनं ददातु मे हरिः शाश्वं वंशनाथो दयानिधि। धर्मार्थकाममोक्षाश्च चतुर्वर्गफलप्रदा वंशाय मे श्रीविष्णो भव सर्वफलप्रदः। यः पठेत् प्रातरुत्थाय विष्णोर्वंशरक्षकं तस्य कुलं चिरं तिष्ठेत् सर्वसौख्यसमन्वितम्। ॐ नमो विष्णवे देवाय वंशनाथाय शाश्वते रक्ष त्वं मम वंशं च दीनबन्धो जनार्दन। सम्पत्तिसिद्धिदं नित्यं सर्वकार्यप्रदायकं वंशरक्षा करो देव गोविन्दं करुणानिधे। दुःखदारिद्र्यनाशाय विष्णो त्वं शरणं गता परिवारं च मे पालय भक्तवत्सल माधव। व्यापारे वा गृहे वा च रोगशोकभयेषु च रक्षणं कुरु मे नित्यं लक्ष्मीनाथ नमोऽस्तु ते। यत्र यत्र कुटुम्बं मे तत्र तत्र जनार्दन सुरक्षा त्वं प्रयच्छाशो सौख्यसम्पत्तिवर्धना। कुलदोषसमुद्भूता विघ्नसन्ततिराशु मे हरस त्वं मधुसूदना वंशपाला नमोऽस्तु ते। सुपुत्रपौत्रसम्पत्तिं सौख्यमायुः सुखं धनं ददातु मे हरिः शाश्वं वंशनाथो दयानिधि। धर्मार्थकाममोक्षाश्च चतुर्वर्गफलप्रदा वंशाय मे श्रीविष्णो भव सर्वफलप्रदः। यः पठेत् प्रातरुत्थाय विष्णोर्वंशरक्षकं तस्य कुलं चिरं तिष्ठेत् सर्वसौख्यसमन्वितम्। ॐ नमो विष्णवे देवाय वंशनाथाय शाश्वते रक्ष त्वं मम वंशं च दीनबन्धो जनार्दन। सम्पत्तिसिद्धिदं नित्यं सर्वकार्यप्रदायकं वंशरक्षा करो देव गोविन्दं करुणानिधे। दुःखदारिद्र्यनाशाय विष्णो त्वं शरणं गता। परिवारं च मे पालय भक्तवत्सल माधव। व्यापारे वा गृहे वा च रोगशोकभयेषु च रक्षणं कुरु मे नित्यं लक्ष्मीनाथ नमोऽस्तु ते। यत्र यत्र कुटुम्बं मे तत्र तत्र जनार्दन सुरक्षा त्वं प्रयच्छाशो सौख्यसम्पत्तिवर्धना। कुलदोषसमुद्भूता विघ्नसन्ततिराशु मे हरस त्वं मधुसूदन वंशपाला नमोऽस्तु ते। सुपुत्रपौत्रसम्पत्तिं सौख्यमायुः सुखं धनं ददातु मे हरिः शाश्वं वंशनाथो दयानिधि। धर्मार्थकाममोक्षाश्च चतुर्वर्गफलप्रदा वंशाय मे श्रीविष्णो भव सर्वफलप्रदः। यः पठेत् प्रातरुत्थाय विष्णोर्वंशरक्षकं तस्य कुलं चिरं तिष्ठेत् सर्वसौख्यसमन्वितं। श्रीविष्णुवंशरक्षास्तोत्रं श्रीविष्णोऽर्पणमस्तु।